च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्धये युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेघस्तमाय च शमरे च नमो हस्ताय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च जगाय च नमः शीघ्रियाय च शीघ्राय च नम ऊर्ण्याय च वस्त्रण्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च कल्भाय च नमो जघन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो उर्भद्याय च